अथ श्री आदित्य कवचम विनियोगः। ओम अस्य श्रीमदादित्य कवच स्तोत्र महामंत्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगति छन्दसि घृणिरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्री सूर्यनारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ वृध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्मब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नास् सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा। घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ वृध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित्
वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा
जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ
इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन्निस्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सृक्किणी ऊरो पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादौ व्रध्नः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः
तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिसकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। श्रीस्कन्दपुराणे गौरीखण्डे आदित्यकवचम् आदित्यार्पणमस्तु। अथ श्रीबटकभैरवहृदयस्तोत्रम्। ॐ प्रणवेशः शिरः पातो ललाटे प्रमथाधिपः कपोलौ कामवपुषो भ्रूभागे भैरवेश्वरः नेत्रयोर्वह्निनयनो नासिकायामघापः ऊर्ध्वोष्ठे दीर्घनयनो ह्यधरोष्ठे भयाशना चिबुके भालनयनो गण्डयोश्चन्द्रशेखरा मुखान्तरे महाकालो भीमाक्षो मुखमण्डले ग्रीवायां वीरभद्रो व्यात् घण्टिकायां महोदरा नीलकण्ठो गण्डदेशे जिह्वायां फणिभूषणा दशने वज्रदशनो तालुके ह्यमृतेश्वरा दौर्दण्डे वज्रदण्डो मे स्कन्धयोः स्कन्दवल्लभा कूर्परे कञ्जनयनो फणौ फेत्कारिणीपतिः अङ्गुलीषु महाभीमो नखेषु अघहावतो कक्षे व्याघ्रासनौ पातो कट्यां मातङ्गचर्मणि कोक्षौ कामेश्वरः पातो वस्तिदेशे स्मरान्तकः शूलपाणिर्लिङ्गदेशे गुह्ये गुह्येश्वरोऽवतो जङ्घायां वज्रदमनो जघने जृम्भकेश्वरः पादौ ज्ञानप्रदः पातो धनदश्चाङ्गुलीषु च दिग्वासो रोमकोपेशो सन्धिदेशे सदाशिवः पूर्वाशां कामपीठस्थः उड्डीशस्थोऽग्निकोणके यां यां जालन्धरस्थो मे नैऋत्यां कोटिपीठगः वारुण्यां वज्रपीठस्थो वायव्यां कुलपीठगः उदीच्यां वाणपीठस्थः ऐशान्यामिन्दुपीठगः ऊर्ध्वं बीजेन्द्रपीठस्थः खेटस्थो भूतलोऽवतो रुरुः वतु मां चण्डो वादे सदावतो गमने तीव्रनयनः आसीने भूतवल्लभः युद्धकाले महाभीमो भयकाले भवान्तकः रक्ष रक्ष परेशाना भीमदंष्ट्रभयापः महाकाल महाकाल रक्ष मां कालसङ्कटात् इतीदं हृदयं दिव्यं सर्वपापप्रणाशनं सर्वसम्पत्प्रदं भद्रे सर्वसिद्धिफलप्रदम् ॐ प्रणवेशः शिरः पातो ललाटे प्रमथाधिपः कपोलौ कामवपुषो भ्रूभागे भैरवेश्वरः नेत्रयोर्वह्निनयनो नासिकायामघापः ऊर्ध्वोष्ठे दीर्घनयनो ह्यधरोष्ठे भयाशना चिबुके भालनयनो गण्डयोश्चन्द्रशेखरा मुखान्तरे महाकालो भीमाक्षो मुखमण्डले ग्रीवायां वीरभद्रो व्यात् घण्टिकायां महोदरा नीलकण्ठो गण्डदेशे
जिह्वायां फणिभूषणा दशने वज्रदशनो तालुके ह्यमृतेश्वरा दौर्दण्डे वज्रदण्डो मे स्कन्धयोः स्कन्दवल्लभा कूर्परे कञ्जनयनो फणौ फेत्कारिणीपतिः अङ्गुलीषु महाभीमो नखेषु अघहावतो कक्षे व्याघ्रासनौ पातो कट्यां मातङ्गचर्मणि कोक्षौ कामेश्वरः पातो वस्तिदेशे स्मरान्तकः शूलपाणिर्लिङ्गदेशे गुह्ये गुह्येश्वरोऽवतो जङ्घायां वज्रदमनो जघने जृम्भकेश्वरः पादौ ज्ञानप्रदः पातो धनदश्चाङ्गुलीषु च दिग्वासो रोमकोपेशो सन्धिदेशे सदाशिवः पूर्वाशां कामपीठस्थः उड्डीशस्थोऽग्निकोणके यां यां जालन्धरस्थो मे नैऋत्यां कोटिपीठगः वारुण्यां वज्रपीठस्थो वायव्यां कुलपीठगः उदीच्यां वाणपीठस्थः ऐशान्यामिन्दुपीठगः ऊर्ध्वं बीजेन्द्रपीठस्थः खेटस्थो भूतलोऽवतो रुरुः वतु मां चण्डो वादे सदावतो गमने तीव्रनयनः आसीने भूतवल्लभः युद्धकाले महाभीमो भयकाले भवान्तकः रक्ष रक्ष परेशाना भीमदंष्ट्रभयापः महाकाल महाकाल रक्ष मां कालसङ्कटात् इतीदं हृदयं दिव्यं सर्वपापप्रणाशनं सर्वसम्पत्प्रदं भद्रे सर्वसिद्धिफलप्रदम् ॐ प्रणवेशः शिरः पातो ललाटे प्रमथाधिपः कपोलौ कामवपुषो भ्रूभागे भैरवेश्वरः नेत्रयोर्वह्निनयनो नासिकायामघापः ऊर्ध्वोष्ठे दीर्घनयनो ह्यधरोष्ठे भयाशना चिबुके भालनयनो गण्डयोश्चन्द्रशेखरा मुखान्तरे महाकालो भीमाक्षो मुखमण्डले ग्रीवायां वीरभद्रो व्यात् घण्टिकायां महोदरा नीलकण्ठो गण्डदेशे जिह्वायां फणिभूषणा दशने वज्रदशनो तालुके ह्यमृतेश्वरा दौर्दण्डे वज्रदण्डो मे स्कन्धयोः स्कन्दवल्लभा कूर्परे कञ्जनयनो फणौ फेत्कारिणीपतिः अङ्गुलीषु महाभीमो नखेषु अघहावतो कक्षे व्याघ्रासनौ पातो कट्यां मातङ्गचर्मणि कोक्षौ कामेश्वरः पातो वस्तिदेशे स्मरान्तकः शूलपाणिर्लिङ्गदेशे गुह्ये गुह्येश्वरोऽवतो जङ्घायां वज्रदमनो जघने जृम्भकेश्वरः पादौ ज्ञानप्रदः पातो धनदश्चाङ्गुलीषु च दिग्वासो रोमकोपेशो सन्धिदेशे सदाशिवः पूर्वाशां कामपीठस्थः उड्डीशस्थोऽग्निकोणके यां यां जालन्धरस्थो मे नैऋत्यां कोटिपीठगः वारुण्यां वज्रपीठस्थो वायव्यां कुलपीठगः उदीच्यां वाणपीठस्थः ऐशान्यामिन्दुपीठगः ऊर्ध्वं बीजेन्द्रपीठस्थः खेटस्थो भूतलोऽवतो रुरुः वतु मां चण्डो वादे सदावतो गमने तीव्रनयनः आसीने भूतवल्लभः युद्धकाले महाभीमो भयकाले भवान्तकः रक्ष रक्ष परेशाना भीमदंष्ट्रभयापः महाकाल महाकाल रक्ष मां कालसङ्कटात् इतीदं हृदयं दिव्यं सर्वपापप्रणाशनं सर्वसम्पत्प्रदं भद्रे
सर्वसिद्धिफलप्रदम्। ॐ प्रणवेशः शिरः पातो ललाटे प्रमथाधिपः कपोलौ कामवपुषो भ्रूभागे भैरवेश्वरः नेत्रयोर्वह्निनयनो नासिकायामघापः ऊर्ध्वोष्ठे दीर्घनयनो ह्यधरोष्ठे भयाशना चिबुके भालनयनो गण्डयोश्चन्द्रशेखरा मुखान्तरे महाकालो भीमाक्षो मुखमण्डले ग्रीवायां वीरभद्रो व्यात् घण्टिकायां महोदरा नीलकण्ठो गण्डदेशे जिह्वायां फणिभूषणा दशने वज्रदशनो तालुके ह्यमृतेश्वरा दौर्दण्डे वज्रदण्डो मे स्कन्धयोः स्कन्दवल्लभा कूर्परे कञ्जनयनो फणौ फेत्कारिणीपतिः अङ्गुलीषु महाभीमो नखेषु अगहावतो कक्षे व्याघ्रासनौ पातो कट्यां मातङ्गचर्मणि कोक्षौ कामेश्वरः पातो वस्तिदेशे स्मरान्तकः शूलपाणिर्लिङ्गदेशे गुह्ये गुह्येश्वरोऽवतो जङ्घायां वज्रदमनो जघने जृम्भकेश्वरः पादौ ज्ञानप्रदः पातो धनदश्चाङ्गुलीषु च दिग्वासो रोमकोपेशो सन्धिदेशे सदाशिवः पूर्वाशां कामपीठस्थः उड्डीशस्थोऽग्निकोणके यां यां जालन्धरस्थो मे नैऋत्यां कोटिपीठगः वारुण्यां वज्रपीठस्थो वायव्यां कुलपीठगः उदीच्यां वाणपीठस्थः ऐशान्यामिन्दुपीठगः ऊर्ध्वं बीजेन्द्रपीठस्थः खेटस्थो भूतलोऽवतो रुरुः वतु मां चण्डो वादे सदावतो गमने तीव्रनयनः आसीने भूतवल्लभः युद्धकाले महाभीमो भयकाले भवान्तकः रक्ष रक्ष परेशाना भीमदंष्ट्रभयापः महाकाल महाकाल रक्ष मां कालसङ्कटात् इतीदं हृदयं दिव्यं सर्वपापप्रणाशनं सर्वसम्पत्प्रदं भद्रे सर्वसिद्धिफलप्रदम् ॐ प्रणवेशः शिरः पातो ललाटे प्रमथाधिपः कपोलौ कामवपुषो भ्रूभागे भैरवेश्वरः नेत्रयोर्वह्निनयनो नासिकायामघापः ऊर्ध्वोष्ठे दीर्घनयनो ह्यधरोष्ठे भयाशना चिबुके भालनयनो गण्डयोश्चन्द्रशेखरा मुखान्तरे महाकालो भीमाक्षो मुखमण्डले ग्रीवायां वीरभद्रो व्यात् घण्टिकायां महोदरा नीलकण्ठो गण्डदेशे जिह्वायां फणिभूषणा दशने वज्रदशनो तालुके ह्यमृतेश्वरा दौर्दण्डे वज्रदण्डो मे स्कन्धयोः स्कन्दवल्लभा कूर्परे कञ्जनयनो फणौ फेत्कारिणीपतिः अङ्गुलीषु महाभीमो नखेषु अगहावतो कक्षे व्याघ्रासनौ पातो कट्यां मातङ्गचर्मणि कोक्षौ कामेश्वरः पातो वस्तिदेशे स्मरान्तकः शूलपाणिर्लिङ्गदेशे गुह्ये गुह्येश्वरोऽवतो जङ्घायां वज्रदमनो जघने जृम्भकेश्वरः पादौ ज्ञानप्रदः पातो धनदश्चाङ्गुलीषु च दिग्वासो रोमकोपेशो सन्धिदेशे सदाशिवः पूर्वाशां कामपीठस्थः उड्डीशस्थोऽग्निकोणके यां यां जालन्धरस्थो मे नैऋत्यां कोटिपीठगः वारुण्यां वज्रपीठस्थो वायव्यां कुलपीठगः उदीच्यां वाणपीठस्थः
ऐशान्यामिन्दुपीठगः ऊर्ध्वं बीजेन्द्रपीठस्थः खेटस्थो भूतलोवतो रुरुः शयाने वतु मां चण्डो वादे सदावतो गमने तीव्रनयनः आसीने भूतवल्लभः युद्धकाले महाभीमो भयकाले भवान्तकः रक्ष रक्ष परेशाना भीमदंष्ट्रभयापः महाकाल महाकाल रक्ष मां कालसङ्कटात् इतीदं हृदयं दिव्यं सर्वपापप्रणाशनं सर्वसम्पत्प्रदं भद्रे सर्वसिद्धिफलप्रदम् ॐ प्रणवेशः शिरः पातो ललाटे प्रमथाधिपः कपोलौ कामवपुषो भ्रूभागे भैरवेश्वरः नेत्रयोर्वह्निनयनो नासिकायामघापः ऊर्ध्वोष्ठे दीर्घनयनो ह्यधरोष्ठे भयाशना चिबुके भालनयनो गण्डयोश्चन्द्रशेखरा मुखान्तरे महाकालो भीमाक्षो मुखमण्डले ग्रीवायां वीरभद्रो व्यात् घण्टिकायां महोदरा नीलकण्ठो गण्डदेशे जिह्वायां फणिभूषणा दशने वज्रदशनो तालुके ह्यमृतेश्वरा दौर्दण्डे वज्रदण्डो मे स्कन्धयोः स्कन्दवल्लभा कूर्परे कञ्जनयनो फणौ फेत्कारिणीपतिः अङ्गुलीषु महाभीमो नखेषु अगहावतो कक्षे व्याघ्रासनौ पातो कट्यां मातङ्गचर्मणि कोक्षौ कामेश्वरः पातो वस्तिदेशे स्मरान्तकः शूलपाणिर्लिङ्गदेशे गुह्ये गुह्येश्वरोऽवतो जङ्घायां वज्रदमनो जघने जृम्भकेश्वरः पादौ ज्ञानप्रदः पातो धनदश्चाङ्गुलीषु च दिग्वासो रोमकोपेशो सन्धिदेशे सदाशिवः पूर्वाशां कामपीठस्थः उड्डीशस्थोऽग्निकोणके यां यां जालन्धरस्थो मे नैऋत्यां कोटिपीठगः वारुण्यां वज्रपीठस्थो वायव्यां कुलपीठगः उदीच्यां वाणपीठस्थः ऐशान्यामिन्दुपीठगः ऊर्ध्वं बीजेन्द्रपीठस्थः खेटस्थो भूतलोवतो रुरुः शयाने वतु मां चण्डो वादे सदावतो गमने तीव्रनयनः आसीने भूतवल्लभः युद्धकाले महाभीमो भयकाले भवान्तकः रक्ष रक्ष परेशाना भीमदंष्ट्रभयापः महाकाल महाकाल रक्ष मां कालसङ्कटात् इतीदं हृदयं दिव्यं सर्वपापप्रणाशनं सर्वसम्पत्प्रदं भद्रे सर्वसिद्धिफलप्रदम् ॐ प्रणवेशः शिरः पातो ललाटे प्रमथाधिपः कपोलौ कामवपुषो भ्रूभागे भैरवेश्वरः नेत्रयोर्वह्निनयनो नासिकायामघापः ऊर्ध्वोष्ठे दीर्घनयनो ह्यधरोष्ठे भयाशना चिबुके भालनयनो गण्डयोश्चन्द्रशेखरा मुखान्तरे महाकालो भीमाक्षो मुखमण्डले ग्रीवायां वीरभद्रो व्यात् घण्टिकायां महोदरा नीलकण्ठो गण्डदेशे जिह्वायां फणिभूषणा दशने वज्रदशनो तालुके ह्यमृतेश्वरा दौर्दण्डे वज्रदण्डो मे स्कन्धयोः स्कन्दवल्लभा कूर्परे कञ्जनयनो फणौ फेत्कारिणीपतिः अङ्गुलीषु महाभीमो नखेषु अगहावतो कक्षे व्याघ्रासनौ पातो कट्यां मातङ्गचर्मणि कोक्षौ कामेश्वरः पातो
वस्तिदेशे स्मरान्तकः शूलपाणिर्लिङ्गदेशे गुह्ये गुह्येश्वरोऽवतो जङ्घायां वज्रदमनो जघने जृम्भकेश्वरः पादौ ज्ञानप्रदः पातो धनदश्चाङ्गुलीषु च दिग्वासो रोमकोपेशो सन्धिदेशे सदाशिवः पूर्वाशां कामपीठस्थः उड्डीशस्थोऽग्निकोणके यां यां जालन्धरस्थो मे नैऋत्यां कोटिपीठगः वारुण्यां वज्रपीठस्थो वायव्यां कुलपीठगः उदीच्यां वाणपीठस्थः ऐशान्यामिन्दुपीठगः ऊर्ध्वं बीजेन्द्रपीठस्थः खेटस्थो भूतलोऽवतो रुरुः वतु मां चण्डो वादे सदावतो गमने तीव्रनयनः आसीने भूतवल्लभः युद्धकाले महाभीमो भयकाले भवान्तकः रक्ष रक्ष परेशाना भीमदंष्ट्रभयापः महाकाल महाकाल रक्ष मां कालसङ्कटात् इतीदं हृदयं दिव्यं सर्वपापप्रणाशनं सर्वसम्पत्प्रदं भद्रे सर्वसिद्धिफलप्रदं श्रीबटकभैरवहृदयस्तोत्रम्। अथ श्रीनवग्रहकवचं ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं मङ्गारकः पातो कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातो हृदयं भृगुनन्दनः जठरं च शनिः पातो जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातो वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तो नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातो योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तो सर्वे ग्राहशुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तो भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुवपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं मङ्गारकः पातो कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातो हृदयं भृगुनन्दनः जठरं च शनिः पातो जिह्वां मेदितिनन्दनः पादौ केतुः सदा पातो वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तो नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातो योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तो सर्वे ग्राहशुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तो भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात्
दारार्थे लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं मङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राहशुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तो भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं मङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तु सर्वे ग्राहशुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेत् ध्रुवम् एतां रक्षां पठेद्यस्तो भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारयेन्नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः
ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं मङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तो नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तो सर्वेग्राः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तो भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवः च या भवेत् बहुवपत्या जीववः सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं मङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तो नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तो सर्वेग्राः शुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तो भक्त्या स प्रयतः सुधीः सचिरायुः सुखी पुत्री रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवः सा च या भवेत् बहुवपत्या जीववः सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं मङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तो नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तो सर्वेग्राः शुभप्रदाः
अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तो भक्त्या स प्रयतः सुधीः स चिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुवपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं मङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तो नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तो सर्वे ग्राहशुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तो भक्त्या स प्रयतः सुधीः स चिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्सा च या भवेत् बहुवपत्या जीववस्सा कवचस्य प्रसादतः ब्रह्मोवाच शिरो मे पातु मार्तण्डो कपालं रोहिणीपतिः मुखं मङ्गारकः पातु कण्ठश्च शशिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च शनिः पातु जिह्वां मेदिति नन्दनः पादौ केतुः सदा पातु वाराः सर्वाङ्गमेव च तिथयोष्टौ दिशः पान्तो नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिङ्गं सदा पान्तो सर्वे ग्राहशुभप्रदाः अणिमादीनि सर्वाणि लभते यः पठेद् ध्रुवम् एतां रक्षां पठेद्यस्तो भक्त्या स प्रयतः सुधीः स चिरायुः सुखी पुत्रे रणे च विजयी भवेत् अपुत्रो लभते पुत्रं धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यां सुरूपां सुमनोहरां रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् जले स्थले चान्तरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं
स्तेयं गुर्वङ्गनागमः सर्वपापः प्रमुच्येत कवचस्य च धारणात् नारी वामभुजे धृत्वा सुखैश्वर्यसमन्विता काकवन्ध्या जन्मवन्ध्या मृतवत्सा च या भवेत् बहुवपत्या जीववत्सा कवचस्य प्रसादतः श्रीग्रहयामले उत्तरखण्डे नवग्रहकवचं नवग्रहादिदेवार्पणमस्तु।